कुब्धामा पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञानुतिरामवान् सुरेशस्सरणं शर्मा विश्वरेता प्रजाभवः अहः संवत्सरोऽव्याला प्रचय सर्वदर्शनः अजः सर्वेश्वर सिद्धा सिद्धे सर्वासुरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिस्मृतः वसुर्वसुमनासज्ञा समात्मा सन्नितस्तमः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रविश्वयोनिस्मृतिस्रः अमृतः सहस्रपास्तारुर्वरारोहो महातपः सर्वतः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्ययो वेदान्तो वेदवित्कविः लोकाध्यक्ष स्वराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्योमः चतुर्दशरा चतुर्भुजः ग्रासिष्ठुर्भोजनं भोक्ता सहिष्णुर्जगदाधीशः अनघो विजयो चेता विश्वयोनिः पुनर्वसुः कुबेन्द्रो वामनप्रांशु अमोघः शुचिर्वचितः अतीन्द्रः सप्रभः सत्को नियमो यमः तेजो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोच्चाहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनित्येशवपुश्रीवान् अमेयात्मा महाद्विकृत् महेशासो महीभक्ता श्रीनिवासः सुखानन्दिः अनिरुद्धस्वरानन्दो गोविन्दो गोविदाम्बतिः बलिचेन्दमनोहंसा सुखद्